मंडूक परीक्षा। बहुवर्षेभ्यः पूर्वं वैज्ञानिकाः मंडूकस्य उपरि एकं परीक्षणम् अकुर्वन्। ते पात्रस्थे क्वथिते जले मंडूकम् अक्षिपन्। मंडूकः झटिति पात्रात् बहिः अकूर्दत। तदनन्तरं ते मंडूकम् शीतजलपूर्णे पात्रे न्यक्षिपन्। मंडूकाय एतत् रोचते स्म, अतः जले एव स्थितवान्। ततः परं वैज्ञानिकाः तस्यैव पात्रस्य अधः अग्निं प्रज्वालितवन्तः। यदा जलम् उष्णम् अभवत् तदा मंडूकः विश्रान्तिं स्वीकुर्वन् तत्रैव अस्वपत्। सः जले सुखम् अन्वभवत् इति कारणात् सः तत्रैव तिष्ठन् पक्वः अभवत्। प्रायशः वयं सर्वे अपि स्वस्य सुखस्थाने भवामः। अस्माकं वासार्थं गृहम् अस्ति, स्वपितुं समीचीना शय्या अस्ति, खादितुं प्रशीतके आहारः अस्ति, विनोदार्थं समीचीनः मित्रगणः, अपि च इतराणि आवश्यकानि सन्ति। वयं श्रमेण एतानि सम्पादयामः, किमर्थं तत् परिवर्तनं करणीयम्? वास्तविकः अयं विषयः यत् वयं सर्वेपि तन्मण्डुकसदृशाः स्मः, यतः वयं सर्वे स्वस्मिन् स्थाने सुखम् अनुभवन्तः, तस्मात् बहिः न निर्गच्छामः, प्रत्युत तत्रैव भवितुम् इच्छामः। जीवने वयं जायावहे अथवा नश्यामः, वयं कदापि एकस्मिन् स्थाने एव न तिष्ठामः। अतः वयं अग्रे न गच्छामः चेत् नूनं पृष्ठतः गच्छामः इत्यर्थः। यदि भवन्तः जीवने श्रेयः इच्छन्ति तर्हि भवतां मार्गे तिष्ठन्त्यः बाधाः अपाकरणीयाः। समृद्धाः जनाः तेषां सुखस्थानात् बहिः आगत्य एव सफलतां प्राप्नुवन्ति।